गुणत्रयविभागयोगः। परं भगवानुवाच परम भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमम् यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गतः इदं ज्ञानमुपाश्रित्य मम शरणमागताः सर्वे विनोपजायन्ते मम योनिमतः ब्रह्मा तस्मिन् गर्भं ददाम्यहम् सम्भवात् सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति तासां ब्रह्ममहद्योनिं सत्त्वं रजस्तमैति गुणा प्रकृतिसम्भवा निबध्नन्ति महाबाहो देहे देहिनोऽयं तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनान्यम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ रजो रागात्मकं विद्धि तृष्णं सङ्गासमत्वम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम् तमस्सज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिः तन्निबध्नाति भारत सत्त्वं सुखे सञ्जयते रजः कर्मणि भारत ज्ञानमावृत्य सुगमः प्रमादे सञ्जयत्युत रजस्तमश्चा विभूय सत्त्वं भवति भारत रजसत्त्वं तमश्चैव तमः सत्त्वं रजस्तुत सर्वद्वारेषु देवेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्या रजस्येतानि जायन्ते विवृते भरतस्य वा अप्रकाशो मृतिर्यश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृते कुरु नन्दन यदा सत्त्वे प्रवृत्ते च तदोत्तम्यां लोकान् अमरान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गीषु जायते तथा प्रलीनश्रमपि मूढयोनिषु जायते कर्मणा सुकृतस्याहो सात्विकं निर्मलं फलम् रजसोजायते ज्ञानं रजसो लोक एव च प्रमादमोहो तमसो भवतो ज्ञानेन च ऊर्ध्वं गच्छन्ति सत्त्वस्ता मध्ये तिष्ठन्ति राजसा जगन्यगुणवृत्तस्ता अधो गच्छन्ति तामसा नान्यं गुणेभ्यः कर्तारं यदा दृष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति गुणानेतानतीत्यत्रि देहि देहसमुद्भवान् जन्ममृत्युजरादुःखै विमुक्ते अर्जुन उवाच कैर्लिङ्गस्त्रीगुणानेता आहितो भवति प्रभो इमाचारः कथं चैतां स्त्रीगुणानतिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न तेषु सम्पत्तानि निवृत्तानि नाशते उदासीनो गुणयो न विचार्यते गुणावर्तन्त इत्येव यो वितच्छते समदुःखसुखस्वस्था समदोषात्मकाञ्चन तुल्यप्रिया प्रियो मानापमानयोस्तुल्या तुल्यो मित्राविपक्षयो सर्वारम्भपरित्यागी गुणातीतः स उच्यते मां च यो व्यभिचारेण भक्तियोगेन सेविता सगुणान् समचित्तेतां ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठायाम् अमृताव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्य च। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः।